कुर्म यश्च पाति जगत्सर्वं यश्च पाति जगत् कुर्म यश्च पाति जगत्सर्वं यश्च पाति जगत्सर्वं चपाति विद्यते यश्च पाति जगत्सर्वं पाति रक्षति यो अनुकंपापरोटति अनुकंपापरः अटति सर्वप्राणिषु यो अनुकंपापरोटति सांबा रुद्रः तमाश्रित्य वयं कुर्मः नमश्शतम्। सरसवाण्याम् अस्माभिः आशीर्वचनं प्राप्ताः। एभ्यः आचार्येभ्यः शर्मा महोदयेभ्यः केन्द्रीय संस्कृत विश्वविद्यालय पक्षतः धन्यवादान् वितनोमि। क्रमः वर्तते अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलसचिवानाम् उद्बोधनस्य। तान् कुलसचिवान् सम्प्रार्थये अत्र आगत्य उद्बोधनं प्रयच्छन्तु। वेणुनाद कृततानदान कलगान रागगति योजना शोभनीय मृदुपादपात कृततालमेलन मनोहरम् पाणि संक्वणित कंकणं च मुहुरं शलंबित कराम्बुजं शोणिबिंब चलदंबरं भजत रासकेळि रसडंबरं। नमस्सभा सरस्वत्यै सभा कल्पतरुं वन्दे विद्वन्मणिगण मंडिताम्। अद्य वस्तुतः अद्य संस्कृतस्य समाराधनम्। अहं चिन्तयामि सर्वप्रथमं मधुकेश्वर भट्ट महोदय उक्तवान् अत्र कुम्भः इति, महाकुम्भः इति। वस्तुतः महाकुम्भस्य आरम्भः आसीत् श्रीमहाविष्णुः अमृत बिन्दून् अत्र योजितवान् इति। एकं बिन्दुं प्रायः अत्र भोपाल् नगरे अपि योजितवान् स्यात्। अतः बाडुगल नागप्रणीश्वर महोदय सदृशाः अत्र विद्वांसः तथैव आभारतात् नाट्यप्रवराः छात्राः अत्र समागताः सन्ति। सर्वान् अहं सर्वप्रथमं प्रणिपत्य नानाशास्त्र अधीष्णाः नैके विद्वत्तल्लजाः नैकभाषा विद्वद्वराः नैकप्रान्तात् समागताः सर्वेभ्यः अपि अहं मम हृदयपूर्वक कार्तज्ञं वितनोमि। यतः भवतां परिश्रमेणेव भारतं विद्यते। किमर्थं भारतं विद्यते इति वदामि। मैक्स मुलर महोदयस्य एकं वाक्यं विद्यते, इफ इंडिया इज डेड वर्ल्ड इज डेड मच बिफोर। इफ इंडिया इज डेड वर्ल्ड इज डेड मच बिफोर। यदि भारतं नश्यति प्रपंचं तत्पूर्वमेव नष्टं स्यात्। यदि संस्कृतं नश्यति संस्कारः सर्वमपि नश्यति। इतः परं किमपि नास्ति संस्कृतं नश्यति चेत्। अतः संस्कृतपोषकाः भवन्तः सर्वे अपि आभारतात् अत्र विराजमानाः सन्ति। विशिष्य अत्र छात्राः कुशीलवाः सरसिकाः नाट्यशास्त्रमर्मज्ञाः अत्र सर्वेपि विराजमानाः सन्ति। तेभ्यः सर्वेभ्यः अपि अहं सादरं नमस्कारान् करोमि। यतः छात्राः यद्यपि अभिनन्दनीयाः तथापि भवतां कला नैपुण्यं दृष्ट्वा अहम् आश्चर्यम् अनुभवामि। अस्माकं माननीयानां कुलपतीनाम् आध्यक्षे कुलपतीनां मार्गदर्शने एतादृशः उत्तमः समवायः अत्र सञ्जातः। इतः पूर्वं प्रायः आचार्याणां कुटुम्बशास्त्री महोदयानां कार्यकाले
आचार्याणां आचार्याः रमाकान्त पाण्डे महाभागाः कौमुदी महोत्सवस्य प्रस्तावं कल्पितवन्तः इति महान् विशेषः। तदानीम् आरभ्य प्रायः एतावत्पर्यन्तं 25 वर्षाणि निरन्तरतया प्रायः इदानीं 27 इति मन्ये अहं नाट्यमहोत्सवस्य तथा निरन्तरतया एषः यज्ञः प्रवर्तते। पूर्वं कौमुदी महोत्सवः आसीत्, अनन्तरं वसन्तोत्सवरूपेण नाट्यमहोत्सवरूपेण, इदानीम् अखिलभारतीय नाट्यस्पर्धारूपेण नाट्यमहोत्सवरूपेण च विराजमाना विद्यते। अत्र परम्परायां नूतनरूपेण अस्माकं कुलपतयः मातृभाषासु अपि अत्र प्रयोगः भवतु इति, संस्कृतेन सह मातृभाषाणाम् अपि जीवनं, संस्कृतं मातृभाषाणां विना अग्रे न गच्छति। अतः अत एव प्रायः प्राचीनकालेऽपि ग्रन्थेषु सर्वत्र प्राकृतस्य उल्लेखं कृतवन्तः स्युः। तेन जनानाम् आनन्दः भवति। वयं सर्वेपि ज्ञातवन्तः अत्र छात्राणां करतलध्वनि मातृभाषया यदा यदा छात्राणां तत्र डैलाग्स् आगच्छन्ति स्म तदानीं तथा सर्वेषां मनसि आनन्दः जायते। यद्यपि संस्कृतेनापि आनन्दम् अनुभूतवन्तः, तथैव तादृश एव रसः मातृभाषासु अपि अस्माभिः दृष्टः। अतः एतादृश नूतन चिन्तनम् अस्माकं कुलपतीनाम् आसीत्। तेषां मार्गदर्शने एव एतादृश नवनवाचाराः इदानीं सम्प्राप्ताः सन्ति। एकं नाट्यविषये वक्तुम् इच्छामि। तेलुगु भाषायां मरो चरित्र इति एकं फिल्म् आगतम् आसीत्। मरो चरित्र के बालचन्द्रन् महोदयस्य एतत् चित्रं, प्रायः हिंदी भाषायामपि एतस्य अनुवादः सञ्जातः अग्रे। आप विश्वास नहीं करेंगे, एक मरो चरित्र फिल्म देखने के बाद वो फिल्म का एंडिंग इस प्रकार का था। तत्र विशांतम युगलद्वयं जो लवर्स है चित्रस्य अन्ते सुसैड कुर्वन्ति। तद् विशांतं भवति स्म, सुसैड कुर्वन्ति इत्युक्ते अत्र परिवारजनाः न अङ्गीकृतवन्तः, अतः तद् सुसैड नोट कृत्वा ते सुसैड कुर्वन्ति। तद् चलनचित्रं दृष्ट्वा प्रायः 358 पेर् युगलं सुसैड कृतवन्तः। तद् तथा अस्माकं फिल्म अथवा नाटकं मनुष्याणाम् उपरि प्रभावं जनयति। अतः अस्माभिः वर्जितस्य, अस्माकं शास्त्रस्य अध्ययनं करणीयमित्येव आशयः। शास्त्रे वर्जितं विद्यते, एतद् न प्रदर्शनीयम् इति। तदेव प्राचीनकालस्य सेन्सर् बोर्ड्। इदानीन्तनकाले सेन्सर् बोर्ड् भिन्नरूपेण नियमानां कल्पनं कृतमस्ति। नाट्यशास्त्रस्य नाट्यमुनयः अस्माकं शास्त्रे एतत् सेन्सार् भवतु इति सेन्सार् नियमान् लिखितवन्तः। अतः सूत्राणि स्वीकृत्य अस्माभिः अवश्यं रङ्गमञ्चस्य गौरवं संरक्षणीयं भवति। एतद् अवश्यं छात्रैः ज्ञातव्यं। द्वितीयमेकं वदामि अहं। If any want to give, before you give yourself rich, आप रिच है तो ही कुछ दे सकते हैं। अहम अत्र केरलतः प्रायः निपिन आगतः इति मन्ये। निपिन आगतः, अनन्तरं पुरीतः सुब्रत् षडङ्गी आगतः स्यात्। एवमेव अत्र अनुपम गर्ग इति भोपालप्रदेशस्य सङ्गीते आसीत्। एते सर्वेपि पूर्वतन अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य छात्राः, इदानीं निदेशकाः। आभारतं तेषां प्रसिद्धिः। अत्र एते इदानीं यदा छात्राः अत्र नाटकं कृतवन्तः तदानीम् एते सर्वेपि नाटकं कृतवन्तः। इदानीमपि अहं स्मरामि, निपिन् महोदयस्य कर्णभारः इति एकं नाटकं प्रदर्शनम् आसीत्। तस्य इदानीमपि अहं स्मरामि। तादृशप्रभावः भवति स्म छात्राणां। यदि भवन्तः स्वयं रिच् भवन्ति चेत् अनन्तरकाले भवन्तः दातुं शक्नुवन्ति। अतः एव अहं कथयन् अस्मि, युवर् सेल्फ् बिफोर् रिच्
बिफोर गिविंग योरसेल्फ मे बी रिच। अन्यथा भवन्तः यदि नाट्यशास्त्रस्य नाट्यसूत्राणां च उपासनां यावत्पर्यन्तं न कुर्वन्ति, अभ्यासं न कुर्वन्ति, तावत्पर्यन्तम् अन्येभ्यः दातुम् अस्माकं समीपे किमपि न भवति। अत एव उच्यते सुभाषितमयैः द्रव्यैः सङ्ग्रहो यः न करिष्यति प्रस्तावनादि यज्ञेषु कां प्रदास्यति दक्षिणाम् इति। अतः भवन्तः प्रथमं नाट्यशास्त्रस्य अध्ययनम् अभ्यासं कुर्वन्तु। भवन्तः भाविनि काले अत्र यथा निपिन् इत्यादि उदाहरणानि अहं यदा उक्तवान् तादृशरूपेण भवन्तः सर्वेपि छात्राः अग्रिमकाले अवश्यं भवन्तु। भवतां परिश्रमेण केवलम् अत्र नाटकेषु पुरस्कारप्रदानं प्राप्तिः वा, भवतां परिश्रमेण संस्कृतभाषायाः जीवनं, प्राचीनभारतरङ्गमञ्चस्य इदानीं जीवनं भवति। यतः आधुनिकरङ्गमञ्चप्रणाली इति पूर्णरूपेण भिन्ना, केवलं प्राचीनप्रणाली यत्र कुत्रापि जीविता इत्युक्ते केवलं संस्कृतछात्राणां केन्द्रीयसंस्कृतविश्वविद्यालयस्य नाटकेषु एव विद्यते। अतः अत्र विद्यमान सर्वेपि छात्राः अध्यापकाः सर्वेपि संश्लाघनीयाः विद्यन्ते। तेभ्यः सर्वेभ्यः अपि अहं भूरिशः वारं वारं प्रणतिः वितनोमि। विशिष्य एकमेव उदाहरणद्वयम् उक्त्वा अहं विरमामि। एकः श्लोकः स्मृतः इदानीं, न कर्मणा न प्रजया न धनेन त्यागेनैकेन अमृतत्वम् आशुः इति। न कर्मणा अस्माकं कार्यम्, उदाहरणार्थम् अहं कुलसचिवः इति, अस्माकं कुलपतयः इति, कर्म अस्माकं कृते एतद् न भवति। उदाहरणात् अमृतत्वं न प्रयच्छति। किमर्थं नाम तद् कुर्ची वदति आप जैसे लोगों को 100 लोगों को मैं पहले ही देख चुका हूं। अतः न कर्मणा अस्माकं न पदेन न प्रजया, उदाहरणार्थ मम माता पिता अत्यन्तं सुप्रसिद्धाः विद्यन्ते, अतः ममापि तादृशं भवति इति, तादृशम् अत्र न भवति। अस्माभिः स्वयं किञ्चित् अर्जनीयम्, अस्माभिः प्रयासः कर्तव्यः। अनन्तरं न धनेन, धनमस्ति इत्यतः अस्माभिः किमपि कर्तुं न शक्यते। तत्र उच्यते आप हॉस्पिटल चले जाइए, जितने भी पैसा है हमारे पास कुछ भी उसके सामने कुछ नहीं है, एक बार हॉस्पिटल का दर्शन करिए। अतः त्यागेन ऐकेन अमृतत्वम् आशुः, अस्माभिः त्यागः कर्तव्यः। कीदृशः त्यागः? अवश्यम् अस्माभिः संस्कृतभाषायाः शास्त्राणां च अध्ययनार्थं समयः प्रदेयः। अवश्यं भवद्भिः उपासना कर्तव्या। अवश्यं यदि नाट्यशास्त्रे भवन्तः अग्रे गन्तुम् इच्छन्ति, कुत्रचित् फिल्म् एक्टर् भवितुम् इच्छन्ति, भवन्तः एव अग्रिमकाले नाट्यनिर्देशनं कर्तुम् इच्छन्ति, अवश्यं भवन्तः इदानीमेव त्यागं कुर्वन्तु। किञ्चित् समयं भवन्तः अभ्यासनिमित्तं प्रयत्नं कुर्वन्तु। किञ्चित् अत्र अस्माभिः कृतमिति समाजं प्रति मा गच्छन्तु। अत्र भोपालप्रदेशे MA नाट्यशास्त्रस्य इदानीम् आविर्भावः अत्र उद्घाटनं जातमस्ति। ये छात्राः इंट्रेस्टेड अत्र रुचिं प्रदर्शयन्ति ते सर्वेपि अत्र आगत्य अवश्यं भवतां MA अथवा PhD अनन्तरं पुनः नाट्यशास्त्रस्य अध्ययनं कर्तुं प्रभवन्ति। तथैव च अत्र नाट्यप्रशिक्षणार्थं सर्टिफिकेट् कोर्सेस् इत्यादिकं विद्यन्ते। तेन माध्यमेन भवन्तः किञ्चित् कालं नूतनशास्त्रस्य अध्ययनार्थं प्रयत्नं कुर्वन्तु इति उक्त्वा विरमामि। धन्यवादः। धन्यवादाः आचार्याः। महत्वपूर्णम् उद्बोधनम् अस्माभिः श्रुतम्। एतदर्थं भवतां कृते धन्यवादाः पुनः एकवारम्। इदानीं क्रमः वर्तते कार्यक्रमस्य अस्य अध्यक्षाणाम् उद्बोधनस्य। अध्यक्षीयोद्बोधनाय आचार्याः रमाकान्त पाण्डे महोदयाः सम्प्रार्थये। आचार्याः पाण्डे महोदयाः परिसरनिदेशकाः कार्यक्रमस्य अस्य अध्यक्षाः। विद्या विद्यत एव यत्र सततं वेद्यो नयो रागिणां यं वैद्यं मनसा प्रपद्य विष व्यालेष्वभिका बुधाः वेदाशेष विचार सीम विलसत् सिद्धांत भूमि समे
विद्युत्यद्यतु हृद्यवद्यमखिलं श्रीवैद्यनाथः शिवः श्रीवैद्यनाथः शिवः। तृतीय अखिल भारतीय रूपक महोत्सवस्य संपन्नता सत्रेस्मिन् अस्माकं समेषां सौभाग्यात् मुख्यातिथित्वेन सम्प्राप्ताः परमपूज्याः आचार्याः मधुगल नागफणि सर महोदयाः ये सद्य एव अस्मिन्नेव वर्षे 26तमे दिनाङ्के पद्मश्रिया समलङ्कृताः येषां कृते वस्तुतः अस्मिन् वर्षे 8 जनाः संस्कृते विद्वांसः पद्मश्रियं लब्धवन्तः। तेषु आचार्याः अन्यतमाः। तत् प्राप्त्यनन्तरं कदाचित् प्रथमा यात्रा अत्रैव अस्माकं प्रार्थनाम् अङ्गीकृत्य तैः कृता। तादृशाः आचार्याः तथैव अस्माकं समादरणीय आचार्य मीरा द्विवेदी महोदया, श्री गणपति हेगड़े महोदयाः गायने संस्कृत संभाषणे शास्त्रेषु च येषां महती गतिः वर्तते। प्रयोगकर्तारः ये सन्ति तादृशाः मार्गी मधु महोदयाः, तेषां मार्गी मधु इत्येव नाम वर्तते। मार्गादेव मधु प्रस्रवति, कथं मधु स्रवति। तो एतादृशाः ते दर्शितवन्तः कथं अस्माभिः अभिनयः करणीयः। एवं अस्माकं कुलसचिवाः आचार्याः आर्जी मुरलीकृष्ण महोदयाः, मधुकेश्वर भट्ट महोदयाः ये वस्तुतः कार्यक्रम निदेशकाः, नीलाभ तिवारी महोदयाः सर्वतः अभिनन्दनीयाः वन्दनीयाः ये सन्ति ते सन्ति अस्माकं कुलपतिचरणाः आचार्याः श्रीनिवास वरखेड़ी महोदयाः, मम सम्मुखे विद्यमाना अस्माकं पूज्या नंदिनी रमणी महोदया, पियाल भट्टाचार्य महोदयाः येषाम् अहं बहुकालात् विचारयामि पियाल शब्दस्य कः अर्थः, किं तत्र एतत् नाट्यं यत् समाश्रितं वर्तते तेन पियाल कथम् आगतं। बहुकालात् अहं विचारं कुर्वन् अस्मि। तादृशाः पियाल महोदयाः, अन्ये अस्माकं ये समीक्षकाः मार्गदर्शकाः प्रेयांसच्छात्राः छात्रश्च। इदानीं 7:30 जायमानं वर्तते, किन्तु किञ्चिदहं वक्तुम् इच्छामि यदि बुद्धिः प्रसरिष्यति तर्हि। वस्तुतः इदं यत् समापन सत्रं वर्तते अथवा समाप्ति सत्रं वर्तते तस्य अर्थः द एंड इति कदापि न भवति, अपितु सम्यक् आप्तिः प्राप्तिः इति समाप्तिः। दिनचतुष्टयात्मके अस्मिन् यज्ञे भगवद्भिः चत्वारो वयं ऋत्विजः स भगवान् कर्मोपदेष्टा हरिः, किन्तु अत्र हरिः कर्मोपदेष्टा अपि वर्तते कर्मकर्ता अपि वर्तते। कर्मोपदेष्टा हरिः वर्तते आचार्य श्रीनिवास वरखेड़ी महोदय। तत्र त्रयः हरयः सन्ति, मधुकेश्वरः हरिः, नीलाभः हरिः, मुरलीकृष्णः हरिः, रमाकान्तः, चत्वारोऽपि हरयः अत्र विलसन्ति। ते एकोऽहं बहुश्याम इति कृत्वा सर्वं हरिमयं वर्तते। एकोऽहं बहुश्याम अथवा प्रत्यभिज्ञा दर्शनस्य शिवः वर्तते, सः यथा विश्वमयतां धारयति नानारूपेषु, तद्वत् वयं तस्यैव आचार्यस्य श्रीनिवास वरखेड़ी महोदयस्य प्रतिनिधिभूताः अत्र समवेताः। तो अत्र अस्माकं चतुर्षु दिवसेषु देवानामिदमामनन्ति मुनयः शान्तं क्रतुं चाक्षुषम्। अयमपि यज्ञशब्देन व्यवतिष्ठः वर्तते नाट्ययज्ञः। तस्य नाट्ययज्ञस्य सम्पादने अस्माभिः किं लब्धं किञ्च त्यक्तम् इति विचारस्य कश्चन अवसरः अत्र भवति। प्रतिवर्षम् अस्माभिः एतत् आयोज्यते। प्रतिवर्षस्य अर्थः भवति अत्र आगत्य वयं कार्यं कुर्मः। एते ये अस्माकं सौभाग्यात् परीक्षकाः आगच्छन्ति ते किञ्चित् अस्माकं कृते निर्दिशन्ति, वयं गत्वा पुनः तस्य अभ्यासं कुर्मः, अनन्तरम् अत्रागत्य कुत्रापि पुनः नाट्यानां प्रस्तुतिं कुर्मः। तो एतत् विचारस्य अवसरं कः ददाति? समापन सत्रं, संपन्नता सत्रम्। अहं दर्शकरूपेण किञ्चित् वक्तुम् इच्छामि। अस्माकं ये छात्राः सन्ति ते सर्वथा अभिनन्दनीयाः वन्दनीयाः।
अहम यदा केंद्रीय संस्कृत विश्वविद्यालय तदानीं राष्ट्रीय संस्कृत संस्थानम् आसीत् यदा अहम तत्र प्रविष्टः जयपुर परिसरे अहम नाटकं कारयामि स्म यदा तदा तेषां संवाद कंठस्थीकरणे अतीव कष्टम् आसीत्। वयं पृष्ठतः प्राउंटिंग पार्श्वस्वरं दद्मः स्म, किन्तु यावन्तः छात्राः अत्र आगताः अस्मिन् मञ्चे तस्य तेन केनापि तेषु केनापि छात्रेण एकमपि पदं न विस्मृतम्। वस्तुतः एतदेव अस्माकं नाट्यस्य लक्ष्यं वर्तते। एकं टेक्स्ट, एकः ग्रन्थः, एकः नाट्य प्रतिः तैः यदि अस्माकं छात्रैः कंठस्थीक्रियते तर्हि अवश्यमेव अस्माकं तु महान् लाभः भवति। एतेषाम् उच्चारणं शुद्धं भवति। एते वस्तुतः क्वचित् क्वचित् मने इयं तपश्चर्या अस्ति एतेषां कृते। उच्चारणे एतेषां या भीतिः वर्तते वक्तव्ये सा दूरी भवति, किन्तु अध्यापकानां यः श्रमः वर्तते सः अतीव न्यूनः वर्तते। अध्यापकाः नाट्यशास्त्रं पठित्वा निर्देशनं न कुर्वन्ति। यथा अस्माकं राजपाली महोदयाः उक्तवन्तः, यथा अस्माकं पियाल भट्टाचार्य महोदय, अहं भवतीयः इति कृत्वा अहं किं वदामि, निस्सङ्कोचेन वदामि। आत्मानमपि तत्रैव भवत्पक्षे एव अहं स्थापयामि। अहं भवद्भ्यः भिन्नः अस्मि इति न, किन्तु अस्माकं कोऽपि निर्देशकः यः कोऽपि भवतु नाट्यशास्त्रं न पठति। यदि अहं न पठामि तर्हि मम छात्रः कथं ज्ञास्यति? रट के आजा, ठीक है, किन्तु पियाल भट्टाचार्य महोदयेन नाट्यशास्त्रं कथं पठितं तेषां छात्राः, तेषां ये अभिनेतारः आसन् तेषां चरित्रे तत्सर्वम् उट्टङ्कितम् आसीत्। अस्माकं भगिन्या रमणी महोदया यत्किमपि पठितं तस्याः पात्रेषु तत् अंकितम् आसीत्। अस्माकं छात्रेषु तत् शास्त्रं न लक्ष्यते इति अस्माकं दोषः वर्तते, छात्राणां दोषः नास्ति। अहं तु एवं चिन्तयामि स्म, पुरस्कारं यः कोऽपि प्राप्नोतु तत्र चिंता नास्ति। वस्तुतः पुरस्कारः नाट्यदर्शनस्य फलमपि न वर्तते। कोऽपि यः परीक्षकः अस्ति नाट्यप्रस्तुतेः परीक्षणमेव कर्तुं न शक्नोति इत्यपि अहं वदामि। यतोहि नाट्यं सामान्यं न भवति। यदा यदा अभिनेता अभिनयं करोति तदा सः विराट् भवति। अस्मिन् यद् ब्रह्माण्डं वर्तते अस्मिन् ब्रह्माण्डे स न माति, तादृशः सः अभिनेता भवति। तस्य परीक्षणे कोऽपि समर्थः न भवति। सः स्वयमपि आत्मपरीक्षणे न सफलः भवति। भगवान् शङ्करः शिवः, परमशिवः यः अस्ति स, अहं तु एवं चिन्तयामि, स एव आत्मनि आत्मानं स्फोरयति, प्रकटयति और स्वयं क्रीडति, बोधयति। अतएव नाट्यस्य परीक्षणं कथमपि कस्यचित् अंशस्य परीक्षणं भवितुमर्हति। नटति मने एकस्य अंशस्य परीक्षणं कथञ्चित् कर्तुं शक्यते, किन्तु सर्वान् भैया थोड़ा चुप रहिए, किन्तु नाटकस्य परीक्षणं सर्वथा अहमपि क्वचित् परीक्षणं कृतवान्, न संभवति। केवलं दर्शकः एव परीक्षणे समर्थः भवति, यः सहृदयः स एव जानाति। अहं बहुत्र ये फेसबुक माध्यमेन अस्माकं पियाल भट्टाचार्य महोदयानां प्रस्तुतिं दृष्टवन्तः, ते मां दूरभाषेण सूचितवन्तः। वो लड़का शंकर जी जो बना था वो सचमुच लड़का था कि कोई और था? मतलब शंकर ही भगवान आ गया था क्या? एवं भ्रमादस्तेषां जनानाम् अभवत्। कथं समय भविष्यति? एवं यदा अस्माभिः भगवदज्जुकीयमिति दृष्टं, मया भारतद्वयं भगवदज्जुकीयस्य निर्देशनं कृतं, किन्तु मम यः गुरुः भवति स्म सः गुरुः बहु उच्चैः वदति। अत्र यः गुरुः आसीत् सः शान्तः मुनिः, तस्य कुत्रापि क्रोधः नास्ति। तस्मिन् दिने मया ज्ञातं वस्तुतः मुनेः इदं लक्षणं, मम तु भ्रान्तिः आसीत्। एवं एते प्रयोगाः किमर्थम् आहूताः आसन् अस्माभिः? भवन्तः सर्वे पश्यन्तु। एवं नाट्यनिर्देशने भवन्तः सर्वे
अग्रगामिनः भवन्तु। अस्माकं कुलपति महोदयानाम् अनुज्ञया अस्मिन् वर्षे अस्माभिः कदाचित् नाट्यनिर्देशनस्य कार्यशाला नाट्यशास्त्र अनुसन्धान केन्द्रे समायोजिता, किन्तु कार्यशालायामपि वयं तथा अवधानं न दद्मः। अतः मया पुनः पुनः अस्माकं ये छात्राः सन्ति तेषाम् अभिनन्दनं क्रियते। ये गुरवः आयाताः निर्देशाय सन्ति ते न आगच्छन्ति। लखनऊ तु केवलम् एकः अस्माकम् अग्रजः धनीञ्झा महोदयः वर्तते, वैयाकरणः, सः आगयाति, अन्ये आगच्छन्ति। वस्तुतः यः नाट्यनिर्देशकः अस्ति तेन अत्र आगन्तव्यं, सः द्रष्टुं शक्नोति कथं कथं निर्देशनम् अत्र जायमानं वर्तते, ये आगताः सन्ति ते कथं कथं किं किं निर्दिशन्ति इति सर्वं एतत् विचारणीयं। तदैव वस्तुतः नाट्यप्रयोगस्य साफल्यं भविष्यति। अन्यथा यत् अस्माभिः अत्र किं क्रियते, यत् कृतं तत् केवलं धारावाहिकनिर्माणस्य अनुकरणमेव। एते वक्तुं न शक्नुवन्ति ये परीक्षकाः, यतोहि अस्माकं एतेषां मनसि कश्चन सङ्कोचः भविष्यति, किन्तु अहम् आत्मसमीक्षणं स्वयमेव कर्तुं शक्नोमि। तो अत्र यथा घटाटोपः प्रसारितः आसीत्, संस्कृतनाट्यस्य संस्कृत रङ्गमञ्चस्य तत् स्वरूपमेव नास्ति। संस्कृतरङ्गमञ्चस्य किमपि स्वरूपम् अस्ति, तस्य कुत्रचित् यदि दर्शनं भवितुमर्हति तर्हि अभिनवभारत्याम् अथ च प्रत्यभिज्ञादर्शनं। भवन्तः तत्र गत्वा द्रष्टुं शक्नुवन्ति। यदि भवन्तः तत् न पठन्ति तथा न अनुभवन्ति तर्हि भवतु नाम भवतां नाट्यनिर्देशनं, मिलन्तु नाम पुरस्काराः, किन्तु संस्कृतरङ्गस्य अभ्युन्नतिः कथञ्चिदपि न भवितुमर्हति। अतः अस्मिन् समापनसत्रे अस्माभिः एतद् विचारणीयं यद् अस्माकं कुलपतिमहोदयैः, अस्माकम् आचार्यैः, अस्माकं पूर्वजैः, पूर्वाचार्यैः, पूर्वकुलपतिभिः यत् सङ्कल्पितमस्ति अभवत्, तस्य पूर्तिः अनेन नाट्यमहोत्सवेन भवति वा न वा, अयं विचारस्य अवसरः अत्र वर्तते। समापनसत्रस्य वस्तुतः एतदेव लक्ष्यम्। अहम् आदिनं सर्वेषां नाटकानां सूक्ष्मेक्षिकया दर्शनं कृतवान्, किन्तु तत्र वस्तुतः केवलं घटाटोपः एव आसीत्, संस्कृतरङ्गस्य लक्षणानि नैवासन् इति अहम् एवं बहु किमपि प्रतिदिनं लिखामि स्म। तत् अतीव कटु भविष्यति, अतः न वदिष्यामि। कटु भविष्यति, भवन्तः रुष्टाः भविष्यन्ति इत्यादि भीतिः मम न भवति। अहं तु यद् वक्तव्यं तद् वदामि, किन्तु एतत् वस्तुतः यदि अस्माकम् इच्छा अस्ति तर्हि नाटकस्य मञ्चनं करणीयं। यदि न रोचते तर्हि अहं वरिष्ठः अस्मि, मम नाम अत्र भवेत् अथवा अहमेव करिष्यामि इति न करणीयं। ये छात्राः इच्छन्ति तेषाम् एव तत्र संयुक्तिः स्यात्, ये न इच्छन्ति तेषां बलात् संयुक्तिः न स्यात्। यतोहि नाट्यशास्त्रम् अस्माकं काचित् विशिष्टा एव परम्परा वर्तते, तस्य किमपि प्रयोजनं वर्तते। अतः तत् प्रयोजनम् आश्रित्य अस्माभिः कार्यं करणीयम् इति वस्तुतः अस्ति। एकस्मिन् दिने अहं कुत्रचित् पठामि स्म, तत्र ग्रन्थस्य नाम न स्मरामि, तत्र सः आचार्यः लिखति नटस्य संवादाः एव मन्त्राः, नटस्य संवादाः एव भवन्ति मन्त्राः, यतोहि तत्र वर्णरचना विगलित वेद्यन्तरतां नयति, अथ च कृत्स्ना कायिकी क्रिया तत्र गलिता भवति। एतत् सर्वं कदा भवितुमर्हति, यदा सः नटः आत्मनि लीनः भवति। और आत्मनि लीनः कदा भविष्यति, यदा गुरोः उपदेशेन पुनः पुनः अभ्यासं करिष्यति। और गुरोः उपदेशः कथं भवति, यथा गुरु साक्षात् अथवा यथा अस्माकम् आमन्त्रित प्रस्तुतीनां दर्शनेन। सः ते ये आसन् अत्र बाधकाः भवन्तु अथवा ये अत्र समागताः आसन्, ते सर्वे कथं कथं कृतवन्तः, एतत् सर्वम् अस्माभिः विचारणीयं। तो एवं कथञ्चित् अहं तु चिन्तयामि शिवसमावेशात्मिका काचित्
स्थितिः अवस्था तत्र भवति। सा अवस्था अस्माकं छात्रैः अवस्थमेव प्राप्तव्या। अस्माकं संस्कृतरङ्गः यः वर्तते तस्य प्रचारः प्रसारः भवेत्। एतदर्थमेव अस्माकं ये कुलपतयः सन्ति, कुलसचिवाः सन्ति, अधिकारिणः सन्ति, ते प्रयतमानाः सन्ति। भवन्तः सर्वे अस्माकं प्रार्थनाम् अङ्गीकृत्य समागताः। समीक्षकत्वेन अस्माकं आचार्य विद्या नंद झा महोदयाः, गुरुचरणाः चौधरी महोदयाः, मातरः चौधरी महोदयाः, राजपाली महोदया, पांडे महोदया, रैदास महोदया, अच्छेलाल महोदया, ये तरुणास्तेजस्विनः अद्यतनीयाः ये वस्तुतः पारंपरिकीं धारामपि जानन्ति अथ च आधुनिकीं धारामपि जानन्ति। तादृशाः मम सम्मुखे विद्यमानाः देशस्य कोणे कोणेभ्यः समीक्षकाः आगताः, अस्माकं ये छात्राः आगताः, तेषां समेषाम् अहम् अभिनन्दनं करोमि। मध्यप्रदेश शासनस्य संस्कृतिविभागः अस्माकं बहु साहाय्यं कृतवान् एतत् सर्वं दत्त्वा। अतः तेषां तत्रत्याः ये अधिकारिणः सन्ति तेषां कृते अहं भूयो भूयो धन्यवादान् वितरामि। वस्तुतः एकं चलचित्रे गीतमस्ति, तुम चले जाओगे तो ये सोचेंगे हमने क्या खोया हमने क्या पाया। एतत् अस्माभिः कथञ्चित् स्मरणीयम्। अनेन नाट्य प्रयोगेण अस्माभिः किं लब्धं किञ्च प्राप्तव्यमस्ति इति सर्वम् अस्माभिः विचारणीयम्। अहं भवद्भ्यः सर्वेभ्यः पुनः पुनः धन्यवादान् वितीर्य विरमामि। धन्यवादः। तेभ्यः आध्यक्षीकर्तृभ्यः आचार्येभ्यः रमाकांत पांडे वर्येभ्यः परिसरस्य निदेशकेभ्यः धन्यवादान् वितनोमि। कालक्रमानुसारेण सूत्रात्मकं धन्यवाद ज्ञापनाय पुरस्कार घोषणा अनन्तरं तस्मात् प्राक् तत्र सूत्रात्मक धन्यवाद ज्ञापनाय अहं साहित्य विद्याशाखायाः अध्यक्षाः आचार्याः सनन्दन कुमार त्रिपाठी वर्याः सम्प्रार्थये आगत्य सूत्रात्मक धन्यवाद ज्ञापनं कुर्वन्तु। नाम तो सभी का बोल देते हैं, लिख करके रखा है। अखिल भुवन जन्मस्थे भंगादिलीले विनत विविध भूत भ्रात रक्षैक दीक्षे श्रुति शिरसि विदीप्ते ब्रह्मणि श्रीनिवासे भवतु मम परस्मिन् शेमुषी भक्ति रूपा। नमः सभाभ्यः सभापतिभ्यश्च। मान्याः आदिनचतुष्टयम् अस्माभिः नाना रसाः आस्वादिताः। अत्र हेतुर्वर्तते अस्य महोत्सवस्य अत्र भोपाल परिसरे संयोजने आयोजने हेतुर्वर्तते संरक्षकत्वम् अस्माकं मान्यानां कुलपतिवर्याणां श्री प्रोफेसर श्रीनिवास वरखेरी वर्याणाम्। अतः तेभ्यः अहं भूयो भूयः प्राक् धन्यवादान् समर्पयामि। अत्र वैशिष्ट्यं वर्तते आचार्याणाम् अस्माकं परिसरप्रमुखाणां प्रोफेसर रमाकांत पांडे वर्याणां यत् नैके कार्यक्रमाः अहमहमिकया अत्र समायान्ति सफलाश्च भवन्ति सर्व एव कार्यक्रमाः। नित्यश्रीर्नित्यमङ्गलं प्रवर्तते अत्र एतेषाम् अत्र वैशिष्ट्यं वर्तते हेतुः। अतः एतेभ्यः अपि अहं भूयो भूयः धन्यवाद राशीन् समर्पयामि। एवं मुख्यातिथित्वेन महान्तः विद्वत्तल्लजाः महाकवयः सहस्रावधानिनः ब्रह्मर्षि मृदुगुल नागफणि शर्मा महोदयाः
लब्ध पद्मश्रीकाः समायाताः एतेभ्यः एवं सारस्वतातिथित्वेन अस्माकं प्रार्थनाम् अङ्गीकृत्य समागताः संस्कृतविभागस्य देहलीस्थ विश्वविद्यालयस्य देहली विश्वविद्यालयस्य आचार्याः आदरणीयाः प्रोफेसर मीरा देवी द्विवेदी महोदयाः सम्मानितातिथित्वेन समागताः सन्ति एमएलए विद्यालयस्य प्राचार्यवर्याः बेङ्गलूरुतः श्री गणपति हेगड़े वर्याः विशिष्टातिथित्वेन समागताः बेङ्गलूरुतः निदेशकाः कुटियाट्टम नेपथ्यकेन्द्रस्य डॉक्टर मार्गिक मधुवर्याः एवं अस्माकं विश्वविद्यालयस्य कुलसचिवाः प्रोफेसर आर.जी. मुरली कृष्णवर्याः अस्माकं प्रार्थनाम् अङ्गीकृत्य समागताः येषां सन्निधानेन इयं सभा राजते एवं संयोजकाः सन्ति अस्माकं परिसरस्य सह निदेशकाः प्रोफेसर निराभ तिवारी महोदयाः एवं प्रोफेसर कृपाशंकर शर्मवर्याः संचालकाः रात्रिन्दिवम् इमे परिश्राम्यन्ति साफल्याय अस्य आयोजनस्य एवमेव कार्यक्रमस्य निर्देशकाः वर्तन्ते आचार्याः मधुकेश्वर भट्ट महोदयाः कार्यक्रम प्रारंभात् प्रागेव अत्र उपस्थाय एभिः सर्वं व्यवसितम् एवं नैके विद्वांसः निर्णायकाः वन्दनीयाः विद्वांसः आहूताः सन्ति तैः अपि कष्टं सोढ्वा अत्र आगम्य इदम् आयोजनं सफलीकृतम् एवमेव आमन्त्रिताः अनेके अतिथयः विद्वांसः नाट्यमर्मज्ञाः नानापरिसरेभ्यः केन्द्रीय संस्कृत विश्वविद्यालयस्य नानापरिसरेभ्यः महाविद्यालयेभ्यश्च आदर्श महाविद्यालय मार्गनिर्देशकाः नाट्य निर्देशकाश्च कुशीलवाः अन्ये च विद्वांसः बन्धवो भगिन्यः विभिन्न समितीनां संयोजकाः सदस्याश्च सर्वैरेव भवद्भिः अयं सारस्वतयागः नाट्यं हि पंचमो वेदः तर्हि अयं ब्रह्मयज्ञः वेदयज्ञः भवद्भिः सफलीकृतः एकतन्त्रेण सर्वेभ्योऽपि भवद्भ्यः सप्रणामं साभारं भूयो भूयः धन्यवादान् समर्पयन् पुनः पुनः प्रणमामि नमो नमः धन्यवादाः पुनः पुनः धन्यवादाः एभ्यः आचार्येभ्यः धन्यवादकर्तृभ्यः आचार्येभ्यः सनन्दन कुमार त्रिपाठी वर्येभ्यः आयोजन समिति पक्षतः धन्यवादान् वितनोमि। इदानीं क्रमः वर्तते फलश्रुति। फलश्रुति कः करिष्यति? अस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य कार्यक्रम निर्देशकाः आचार्याः मधुकेश्वर भट्ट महोदय। अहं स्वकीयां भूमिकां गौणीकृत्य सूत्रम् एतेषाम् आचार्याणां समर्पयामि। सभी को नमस्कार। एक पांडुलिपि में पहले लेखक होते थे, वो लेखक कहते हैं पांडुलिपि में यादृशं पुस्तकं दृष्टं तादृशं लिखितं मया, यदि शुद्धम अशुद्धम वा मम दोषो न विद्यते। ऐसा ही है जो मैं उपस्थापन करूंगा, जो भी आप मैं वाचक हूँ न तो लेखक। इसके लिए अभी उद्घोषणा करता हूँ। तो सभी अतिथियों से मैं अनुरोध करता हूँ कृपया मंच के सामने पधारे। अत्र माननीय कुलपतीनाम् उपस्थितिः
अपेक्षिता आसीत्, किन्तु अद्य तेषां डिलीट् उपाधिः कान्वोकेशन् मध्ये अत्र कार्यक्रमे ते निमग्नाः। अस्माकं विश्वविद्यालयस्य गौरवम् आधुनिकविश्वविद्यालयेन कुलपतिमहोदयानां कृते अद्य डिलीट् उपाधिः प्रदत्तः वर्तते। अस्माकं विश्वविद्यालयस्य गौरवस्य अयं विषयः विद्यते। एवं अत्र ये पुरस्कारभाजः वर्तन्ते, अपि च ये अत्र स्वकीयं नाटकम् अथवा रूपकम् उपस्थापितवन्तः, तेषां सर्वेषामपि प्रायः प्रथम द्वितीय तृतीय पुरस्कारं विहाय अन्येषामपि अत्र 10,000 रूपक धनराशिः अत्र प्रदीयते सर्वेषां कृते, सर्वेषां परिसराणां कृते ये अत्र रूपकम् उपस्थापितवन्तः। अपि च प्रथमपुरस्कारं प्राप्तवतः गणस्य कृते 50,000 रूप्यकाणि अत्र प्रदीयन्ते। कुलपतीनाम् उद्घोषणा कृता। एवमेव द्वितीयस्थानं ये प्राप्नुवन्ति तेषां 30,000, एवमेव तृतीयस्थानं ये प्राप्नुवन्ति तेषां 20,000 रूप्यकधनराशिः कुलपतिमहोदयैः उद्घोषितः वर्तते। अधुना अहम् अत्र उद्घोषयामि। सम्पूर्णेषु रूपकेषु सर्वोत्तम अभिनेत्री इति पुरस्कारं प्राप्नोति वन्दना सनातनधर्म आदर्श संस्कृत महाविद्यालय डोगी विषम परिणयम् इति रूपके दुश्शीला इति पात्रं निरूढवती। दुश्शीला सर्वोत्तम अभिनेत्री इति पुरस्कारं इयं बालिका प्राप्नोति। दुश्शीला पात्रं निरूढवती। वयं करतलध्वनिना अस्याः प्रोत्साहनं करिष्यामः। यतोहि पात्रं न्यूनं स्यात्, किन्तु पात्रनिर्वहणं कथं कृतं तत् मुख्यं भवति। एवमेव सर्वोत्तमः अभिनेता इति पुरस्कारं प्राप्नोति अमर गंटमल कालियाचक विक्रम किशोर आदर्श संस्कृत महाविद्यालय पश्चिम बंगः श्रेष्ठी पात्रम् अभिनीतवान्। करतलध्वनिना एते अस्य संवर्धनं वयं करिष्यामः। एवमेव सर्वोत्तम पोषक नटः अत्र पुरस्कारं प्राप्नोति अनिरुद्ध एस काकत्कर केंद्रीय संस्कृत विश्वविद्यालयस्य राजीव गांधी परिसरस्य अयं छात्रः वसन्तः सूत्रधारः मृदङ्गवादकः गायकश्च एतत् पात्रचतुष्टयं निरूढवान्। एवं सर्वोत्तम पोषक नटी इति पुरस्कारं प्राप्नोति आनंदी अग्रवाल केंद्रीय संस्कृत विश्वविद्यालयस्य लखनऊ परिसरस्य छात्रा यमराज सहोदरी पात्रं निरूढवती नेत्रलीलायितम् इति रूपके। आनंदी अग्रवाल एवं सर्वोत्तम हास्यनटः इति पुरस्कारं प्राप्नोति साहिलः केंद्रीय संस्कृत विश्वविद्यालयस्य वेदव्यास परिसरस्य छात्रः जानुक इति पात्रं निरूढवान्। आनंदी अग्रवाल सर्वोत्तम पोषक नटी
अवश्यम्। सर्वोत्तम पोषक नटी एवमेव सर्वोत्तम हास्य नट पुरस्कारं प्राप्त साहिलः आनंदी अग्रवाल एवं सर्वोत्तम हास्य नटी पुरस्कारं प्राप्नोति हास्य नटः साहिलः। हास्य नटी पुरस्कारं प्राप्नोति अंजलि केंद्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरस्य पल्लीकमलम् इति रूपके कंचनकणिका इति पात्रं निरूढवती। सर्वोत्तम आहार्य व्यवस्थायाः कृते पुरस्कारं प्राप्नोति केंद्रीय संस्कृत विश्वविद्यालयस्य रणवीर परिसरः भासोहासः सर्वोत्तम आहार्य व्यवस्थायाः पुरस्कारं प्राप्नोति। तस्य परिसरस्य मार्गदर्शकाः कृपया मञ्चम् आगच्छन्तु। सर्वोत्तम आहार्य व्यवस्था पुरस्कारं प्राप्नोति भासोहासः इति रूपकं केंद्रीय संस्कृत विश्वविद्यालयस्य श्री रणवीर परिसरेण अभिनीतम् इदं रूपकम्। सर्वोत्तम रंगमंच व्यवस्था पुरस्कारं रंगमंच व्यवस्थायाः कृते पुरस्कारं प्राप्नोति कौंडिन्य प्रहसनं केंद्रीय संस्कृत विश्वविद्यालयस्य सदाशिव परिसरः कौंडिन्य प्रहसनं तस्य गणस्य मार्गदर्शकाः कृपया मञ्चम् आगच्छन्तु। झटिति आगच्छन्तु, मञ्चम् आगच्छन्तु। सदाशिव परिसरस्य छात्र मार्गदर्शकाः एवमेव सर्वोत्तम संगीत संयोजन पुरस्कारं प्राप्नोति केंद्रीय संस्कृत विश्वविद्यालयस्य वेदव्यास परिसर संस्कृत विश्वविद्यालयः सर्वोत्तम निर्देशन पुरस्कारं प्राप्नोति पल्लीकमलं केंद्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरेण अभिनीतं रूपकं तस्य मार्गदर्शकाः कृपया मञ्चम् आगच्छन्तु। पल्लीकमलं तस्य गणस्य मार्गदर्शकाः एवं अखिल भारतीय रूपक महोत्सवे तृतीय पुरस्कारं प्राप्नुतः अत्र
सुशीला गुरुवायूरपरिसरेण अभिनीतं रूपकं सुशीला एवमेव कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयेन अभिनीत विकसतु एषा कलिका अपि च सुशीला गुरुवायूरपरिसरेण अभिनीतं रूपकम् अखिल भारतीय रूपक महोत्सवे तृतीय पुरस्कारं प्राप्नोति। तस्य परिसरस्य मार्गदर्शकाः अपि च छात्राः कृपया मञ्चमागच्छन्तु। एवमेव ततः परं विकसतु एषा कलिका कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयेन अभिनीतं रूपकमिदं विकसतु एषा कलिका आदौ गुरुवायूर परिसरस्य सर्वेपि छात्राः कृपया मञ्चमागच्छन्तु। झटिति गुरुवायूर परिसरस्य छात्राः झटिति आगच्छन्तु। मार्गदर्शकाः अपि क्रमेण उपविशन्तु कृपया। अस्तु, धन्यवादाः गुरुवायूर परिसरस्य मार्गदर्शकानाम् अपि च वयमपि एतेषाम् अभिनन्दनं करतलध्वनिना करिष्यामः। अपि च कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य छात्राः कृपया मञ्चमागच्छन्तु। एवम् अनेन मार्गेण गच्छन्तु। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयः द्वितीय पुरस्कारं प्राप्नोति। विकसतु एषा कलिका। एवं अखिल भारतीय रूपक महोत्सवे द्वितीय पुरस्कारं प्राप्नोति वासंतिका स्वप्नम राजीव गांधी केंद्रीय संस्कृत विश्वविद्यालय करतलध्वनिना एतेषाम् अभिनन्दनं वयं करिष्यामः। कृपया एक बार मौन रहिए। एक निवेदन है, आप संस्कृत के अभिमानी है, संस्कृतस्य अभिमानिनः भवन्तः वर्तन्ते। गतदिने अस्माकं पार्लिमेंट मध्ये कश्चन विषयः जातः वर्तते, अतः भवन्तः सर्वेपि भवता भवत्सु निवेदनमस्ति, कृपया तस्य खण्डनं कुर्वन्तु। क्वचित् संस्कृतस्य विषये विरोधः जातः, तस्य वचः कृते भवन्तः ब्लॉग मध्ये वा भवतां वाट्सअप मध्ये भवतां अपि च फेसबुक मध्ये कृपया तस्य विरुद्धं एतत् कुर्वन्तु। ये हम सारे जो संस्कृत के लोग यहाँ हैं उनसे एक ये प्रार्थना है, और सबको पता होगा कि लोकसभा में
किसी एक नास्तिक व्यक्ति ने, मैं तो नास्तिक ही बोलता हूँ, ये तो ही नास्तिको वेद निंदका, तो जिसने संस्कृत की निंदा की, और हमारे जो लोकसभा अध्यक्ष हैं बिरला जी, उन्होंने ये कहा कि संस्कृत के बिना भारत नहीं चल सकता, वो समस्त भारत की भारतीय भाषाओं की जननी है। तो हम लोगों को व्हाट्सएप में और फेसबुक में और भी लेटर, इंस्टा फिंस्टा जो भी होता है, सब मैं नहीं जानता, आप लोग ज्यादा जानते हैं, उसमें उस सांसद की, उस पार्टी की घोर निंदा करना चाहिए और बिरला जी की का समर्थन करना चाहिए, अभिनंदन करना चाहिए। हम अभी सब उठ के एक स्वर से जय संस्कृतम जय तु भारत। संस्कृत विश्वविद्यालय का जो भी ब्लॉग अवश्य लिखना है, ये आदेश है, निर्देशन नहीं है, आदेश है, आदेश का पालन करना है। अखिल भारतीय रूपक महोत्सवे प्रथम स्थानं प्राप्नोति पल्ली कमलम केंद्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरे नीतं रूपकं भोपाल परिसरस्य अभिनेतारः कृपया मंचम् आगच्छन्तु। पल्ली कमलम इति रूपकम् अभिनीतम्। अल्लाह कम होने के बाद अभी शांत होंगे, उसके बाद अब गणस्य मार्गदर्शकाः अपि च ये अभिनेतारः ये वर्तन्ते कृपया मंचम् आगच्छन्तु। झटिति जय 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 महाकाल, जय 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 महाकाल, जय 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 महाकाल। सभी से निवेदन है, कृपया यहीं पर अवधान दीजिए। सभी छात्रों से कीजिए, शांति मंत्र से ये इस कार्यक्रम का समापन होगा। कृपया आपके वहीं पर खड़े हो जाइए, आपके स्थान पर ही। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति।